श्रीमन्नारायणीयं 70వ दशकं सुदर्शनशापविमोचनम् इति त्वयि रसाकुलं रमितवल्लभे वल्लभा कथाभिपुरमम्बिका कमितुरम्बिका कानने समेत्य भवता समं निशिनिषेव्य दिव्योत्सवं सुखं शुशुपुरक्रचीत् व्रजमुक्रनाकस्तदा समुन्मुखमतोन्मुखैरभिहतेऽपि तस्मिन् बलात् अमुञ्जति भवत्पते न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पशतं पबौ निजां तनुं समुपसाद्य वैद्याधरीं सुदर्शनधरप्रभो ननु सुदर्शनाख्योऽस्म्यहं मुनीन् क्वचिदपाहसं तहियुत मां व्यदुर्वाहसं भवत्पदसमर्पणात् अमलतां गतोऽस्मीत्यसौ स्तुवन्निजपदं ययौ व्रजपदञ्जगोपामुतां कदापि खलु शीरिना विहरति द्वयी स्त्रीजनैः जहारधनदानुकः स किल शङ्गसूडो बलाः अधिधृतमनुधृत तव मतमुक्तनारीजनं रुरोजितशिरोमणिं हलभृते च तस्या तदाह दिनेषु च सुहृज्जनैः सह वनेषु लीलापरं मनोभवमनोहरं रसितवेणुनादामृतं भवन्तममरीतृषाम् अमृतपारनादायिनं विचिन्त्य किमुनालपन् विरहतापिता गोपिकाः भोजराजपृथकस्वत कश्चेत् कष्टदुष्टपददृष्टिररिष्टः निष्ठुराकृतिरभष्टुनिनाद दिष्टते स्म भवते वृषरूपी शाक्वरोत जगति धृतिहारी मूर्तिमेष बृहतीं प्रददानः भङ्क्तिमाशु परिपूर्ण्य पशूनां सन्दसां निधिमवाप भवन्तं तुङ्गशृङ्गमुखमाश्वभियन्तं शङ्गगृह्य रपसादभियन्तं पत्ररूपमपि दैत्यं भद्रं मर्तयन्त्यमदयः सुरलोकं चित्रमद्य भगवन् वृषगादात् सुस्थिराजनी वृष्टिर्दिरुर्व्यां वर्तते च वृषद् चेतसि भूयान् मोदयित्यभिनुदोऽसि सुरैस्त्वम् औक्षकानि परिधावत दूरं वीक्ष्यतामयमिहोक्षविभेति इत्थमातः सितैः सह गोपैः केहकस्त्वम् अववादपुरेश सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।